ओम श्री गुरुभ्यो नमः। हरि ओम। ओम समिद्धो विश्वतस्पतिः पवमानो विराजति प्रीणन् वृषा कनिक्रदत् तनूनपात् पवमानशृङ्गे शिशानो अर्षति अन्तरिक्षेण रारजत् ईलेऽन्यः पवमानो रयिर्विराजति द्युमान् मधोर्धाराभिरोजसा बर्हिः प्राचीनमोजसा पवमानस्तृणन् हरिः देवेषु देव ईयते उदातैर्जिहते बृहद्वारो देवीर्हिरण्यैः पवमानेन सुष्टुताः सुशिल्पे बृहतीमहि पवमानो वृषण्यति नक्तोषासा न दर्शते उभा देवा नृचक्षासा होता आरादैव्या हुवे पवमान इन्द्रो वृषा भारती पवमानस्य सरस्वतीलामही इमन्नो यज्ञमगमन्तिस्रो देवीसुपेशसः त्वष्टारमग्रजां गोपां पुरो यावानमाहुवे इन्दुरिन्द्रो वृषा हरिः पवमानः प्रजापतिः वनस्पतिं पवमानमध्वासमङ्धिधारया सहस्रवल्शं हरितं भ्राजमानं हिरण्ययम् विश्वे देवा स्वाहा कृतिं पवमानस्यागतं वायुर्बृहस्पतिः सूर्योऽग्निरिन्द्रः सजोषसः मन्द्रया सोमधारया वृषा पवस्पदेवयुः अव्यो वारेष्वस्मयुः अभित्यं मद्यं मदमिन्दविन्द्र इति क्षर अभिवाजिनो अर्वतः अभित्यं पूर्व्यं मदं सुबानो अर्षपवित्र अभिवाजमुतश्रवः अनुद्रप्सा स इन्दव आपो न प्रवतासरन् पुनाना इन्द्रमाशत यमत्यामिव वादिनं मृजन्ति योषणो दश वने क्रीळन्तमत्याविं तङ्गोभिर्वृषाणं रसं मदाय देववीतये सुतं भराय संसृज देवो देवाय धारयेन्द्राय पवते सुतः पयो यदस्य पीपयत् आत्मा यज्ञस्य रंह्या सुष्वानः पवते सुतः प्रत्नन्निपाति काव्यम् एवापूनान इन्द्रयुर्मदं मदिष्ठवीतये गुहाचिद्दधिषे गिराः असृग्रमिन्दवः पथा धर्मन्नृतस्य सुश्रियाः विदाना अस्य योजनं प्रधारा मध्वो अग्र्यो महीरपो विगाहते अहविर्हविष्वन्द्याः प्रयुजो वाचो अग्र्यो वृषावचक्रदध्वने सद्माभिसत्यो अध्वरः पर्यत्काव्या कवर्नृम्णावसानो अर्षति स्वर्वाजी सीशासति पवमानो अभिस्पृधो विशो राजे एव सीदति
यदीहि मृण्वन्ति वेधसाः अव्यो वारे परिप्रियो हरिर्वनेषु सीदति रेभो वानुष्यते मती स वायुमिन्द्रमश्विना साकं मदेन गच्छति रणायो अस्य धर्मभिः आमित्रावरुणा भगं मध्वः पवन्त ऊर्मयाः विदाना अस्य शक्मभिः अस्मभ्यं रोदसीरयं मध्वो वाजस्य सातये श्रवो वसूनि सञ्जीतम् एते सोमा अभिप्रियम् हरिः ओम्।